वेदसे स्वाहा पाहि नो विश्ववेदसे स्वाहा यज्ञं पाहि विभावसो स्वाहा सर्वं पाहि सदकृतो स्वाहा पाहि नो अग्नये नसे स्वाहा पाहि नो विश्ववेदसे स्वाहा यज्ञं पाहि विभावसो स्वाहा सर्वं पाहि शतक्रतो स्वाहा पाहि नो अग्नये नसे स्वाहा पाहि नो विश्ववेदसे स्वाहा यज्ञं पाहि विभावसो स्वाहा सर्वं पाहि शतक्रतो स्वाहा पाहि नो अग्न एकया वायुर द्वितीयया वाशूर्जं तृतीयया वाहि गीर्भिश्च वसुभिर्वसो स्वाहा पाहि नो अग्नयेकया वाक्युत द्वितीयया वाक्यूर्जं तृतीयया पाहि गीर्भिश्च दस्रुभिर्वसो स्वाहा पाहि नो अग्नयेकया वाक्युत द्वितीयया वाक्यूर्जं तृतीयया पाहि गीर्भिश्च दस्रुभिर्वसो स्वाहा यच्छन्तसां वृषभो विश्वरूपछन्दो अभ्यश्चन्दागुंस्या विवेश यश्चन्दसा वृषभो विश्वरूपश्चन्दो अभ्यश्चन्दागुस्या विवेश यश्चन्दसा वृषभो विश्वरूपश्चन्दो अभ्यश्चन्दागुस्या विवेश सदागुंसिक्यः सचागुंशिक्यः पुरोवाचोपनिषत् इन्द्रो अज्येष्ठः इन्द्रो अज्येष्ठः सदागुंसिक्यः पुरोवाचोपनिषत् इन्द्रो अज्येष्ठः सचागुंशिक्यः पुरोवाचोपनिषदिन्द्रो अज्येष्ठः सचागुंशिक्यः पुरोवाचोपनिषदिन्द्रो अज्येष्ठः इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः तथा पितृभ्यो भूर्भुवः सुवच्छन्तवो स्वधा पितृभ्यो भूर्भुवः सुवच्छन्दवो इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवच्छन्तवो इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवच्छन्दवो इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवच्छन्दवो सदागुंसिक्यः पुरोवाचोपनिषत् इन्द्रो अज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवच्छन्तवो सचागुंशिक्यः पुरोवाचोपनिषदिन्द्रो अज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवच्छन्दवो सचागुंशिक्यः पुरोवाचोपनिषदिन्द्रो अज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवच्छन्दवो नमो ब्रह्मणे धारणं मे नमो ब्रह्मणे धारणं मे अस्त्वनिरागाय अस्त्वनिराकरणम् नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणम् नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणम् नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणम् धारयिता भूयासम् नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणम् धारयिता भूयासम् नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूयासम् नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूयासम्
कर्णयोः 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 श्रुतं मा श्रुतं मा श्रुतं मा चोऽध्वम् च्योऽध्वं च्योऽध्वं कर्णयोः श्रुतं मा चोऽध्वम् कर्णयो श्रुतं मा च्योऽध्वं कर्णयो श्रुतं मा च्योऽध्वं मामयुष्यवो माममुष्यवो ममामुष्यवो ममामुष्यवो चोऽध्वम् ममामुष्यवो च्योऽध्वं ममामुष्यवो च्योऽध्वं ममामुष्यवो कर्णयोः श्रुतं मा चोऽध्वम् ममामुष्यवो कर्णयो श्रुतं मा च्योऽध्वं ममामुष्यवो कर्णयो श्रुतं मा च्योऽध्वं ममामुष्यवो नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूयासं कर्णयोः श्रुतं मा चोऽध्वम् ममामुष्यवो नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूयासं कर्णयो श्रुतं मा च्योऽध्वं ममामुष्यवो नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूयासं कर्णयो श्रुतं मा च्योऽध्वं ममामुष्यवो ऋतं तपः सत्यं तपः ऋतं तपः सत्यं तपः तपः सत्यं तपः ऋतं तपः ऋतं तपः ऋतं तपः श्रुतं तपः श्रुतं तपः श्रुतं तपः शान्तं तपो शान्तं तपो शान्तं तपो तमस्तपः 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 तमस्तपो शमस्तपो शमस्तपो दानं तपो तानं तपो तानं तपो यज्ञं तपो यज्ञं तपो यज्ञं तपो भूर्भुवस्सुव ब्रह्मैतते भूर्भुवस्सुवर्ब्रह्मैतदे भूर्भुवस्सुवर्ब्रह्मैतदे उपासेतत्तपः वा आसेदत्तपः वा आसेदत्तपः ऋतं तपः सत्यं तपः श्रुतं तपः ऋतं तपः सत्यं तपः श्रुतं तपः ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपो दमस्तपः शान्तं तपोदमस्तपः शान्तं तपोदमस्तपः ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपो सत्य दमस्तपः ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपोदमस्तपः ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपोदमस्तपः समस्तपो दानं तपो समस्तपो दानं तपो समस्तपो दानं तपो यज्ञं तपो भूर्भुवस्सुवः यज्ञं तपो भूर्भुवस्सुवः यज्ञं तपो भूर्भुवस्सुवः ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपो दमस्तपः समस्तपो दानं तपो यज्ञं तपो भूर्भुवस्सुवः ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपो दमस्तपः शमस्तपो तानं तपो यज्ञं तपो भूर्भुवस्सुवः ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपो दमस्तपः शमस्तपो तानं तपो यज्ञं तपो भूर्भुवस्सुवः ब्रह्मैतदुपास्य ब्रह्मैतते ब्रह्मैतते उपासेतत्तपः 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 ब्रह्मैतदुपासेतत्तपः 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 ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपो
तमस्तप समस्तपो दानं तपो यज्ञं तपो भूर्भुवस्सुवर्ब्रह्मेतत्तुपा आसेतत्तपः ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपो तमस्तप शमस्तपो दानं तपो यज्ञं तपो भूर्भुवस्सुवर्ब्रह्मेतदुपा आसेतत्तपः ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपो तमस्तप शमस्तपो दानं तपो यज्ञं तपो भूर्भुवस्सुवर्ब्रह्मेतदुपा आसेतत्तपः